शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवधनं ध्यायेत्सर्वविघ्नोपसान्तयेत् व्यासं वसिष्ठनप्तारं त्यक्तपौत्रमकल्मषं परासरात्मजं वन्दे सुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिधये वासिष्ठाय नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे ॐ नमो विष्णवे प्रभविष्णवे विष्णवे श्रीवैसम्पायनं वाचा श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः पुनरेवा पुनरेवाभ्यभाषता युधिष्ठिरं वाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कम कमर्चन्तः प्राप्नुयुः मानवाशुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यतेजं तु जन्मसंसारबन्धनात् श्रीभीष्मं वाचा जगत्प्रभुं जैवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोस्थितः तमेव नित्यं भक्त्या पुरुषमव्ययं ध्यायं स्तुवन्नमस्य यजमान नः तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनादं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्येन्नरः सदा यो महत्तेजः परमं यो महत्तपः यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यत सर्वाणि भूतानि भवन्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेवायुगक्षये तस्य लोकप्रदानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुर्नाम सहस्रस्य वेदव्यासो महामृनिः छन्दोऽनुष्टुप्तदा देवः भगवान् देवकीसुतः अमृतांसुद्भवो वैजं त्रिसामाहृदयं तस्य शान्तर्देवी विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां सुद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्कबृन्नन्दकी चक्रीति कीलकम् शाग्गदन्वागदादर इत्यस्त्रं रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्धे सहस्रनामजपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् మాలాక్లుప్తనస్త స్ఫటిమణి నిభై మౌక్తికై మండితాంగ శుభ్రైరబ్రైరద్రైరుపరిచిత విరచై ముయూషవర్షై ఆనందనియాత్ అరినళినగదాంక పాణి ముక భూ పాదయస్ నాభియొరనిల చంద్ర సూర్య నేత్రే కర్ణవాసీరోధ్యౌ ముఖమీ దహనోయోయమద్భి अन्तस्तं यस्य विश्वं भोगि गंदर्व चित्रं रं रम्यते तं त्रिभुनवपुषं विष्णुमीसं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं सुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनादम् मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भीताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनादं नमस्तमस्तभूतानामादिभूताय बूभृते अनेकरूपरूपाय विष्णवेप्रभ विष्णवे सशङ्खचक्रं स किरीटकुण्डलं स पीतवस्त्रं सरसिरूपेक्षणं सहारवक्षस्तलसोभि कौस्थभं नमामि विष्णुं शिरसा चतुर्भुजं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्ष संमिणि सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमाङ्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षर एव च योगो योगविदाम् नेता पुर प्रधानः पुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वस्य वस्ताणुःपूताधिरिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादिश्च पुष्कराक्षो महास्वनः अनादिनिदनोदाता विदाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्तास्तविष्टस्तविरो अग्राह्यक् शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतश्चित्ककुब्दामपवित्रं मङ्गलं परम् ईशानप्राणदप्राण्यो ज्येष्यश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावीविक्रमः अनुत्तमो दुरादर्शकृतज्ञकृतिरात्मवान् सुरेशः शरणं सर्वविश्वरेता प्रजा भवः अहत्संवत्सरो व्याळप्रत्ययः शर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिस्सर्वादिरच्युतः वृषका वृषाकपिरमेयात्मा सर्वयोगविनिस्पृतः वसुर्वसमना सत्यः समात्मा संमितः समः अमोघः पुण्डरी वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विस्वयोनिचुस्रवा अमृत शाण वरारोहो महातपा सर्वगसर्वान सेनो जनादन वेदो वेद विद्यंगो वेद वेद विकोकाध्यक्ष चतुरात्मा चुरात्मा चतुर्व्यूहतुर्दंशुच्चतुर्भुज ब्राजिष्टुबो जनम भोक्ता सहिष्णुर्गदा दिगज अनघोविजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसु अमोघः सुचिरोर्जितः अतीन्द्रियः सङ्गः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरहामाधवो मधुः अतीन्द्रियो महामायो महात्साहो महाबलः महाबुद्धिर्महावीर्यो महा अनिर्देश्य वपुश्रीमान् अमेयात्मा महादृदृ महेश्वासो महीभर्ता श्रीनिवासस्सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतापाः पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक्सिंहासन्दाता सन्धिमान् स्थिरहा अजो दुर्मर्षणः सहस्रा विसृतात्मा सुरारिहा गुरुर्गुरुत्तमोदामः सत्यस्सत्यपराक्रमः निमिषो निमिषसृग्वीवाचस्पतिरुदारदीः अग्रणि ग्रामणि श्रीमान्यायो नेतासमीरणः सहस्रमुर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहस्संवर्तको वह्निरृनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधु जिह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृचिः सिद्धार्थस्सिद्धिसङ्कल्पस्सिद्धिदसिद्धिसाधनः वृषा हि वृषभोविष्णुर्विश्वपर् वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तस्रुतिसागरः सुबुजो दुर्धरो माग्मीमहेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपसिपिबिष्टप्रकाशनः ओजस्तेजोद्युतिधरप्रकाशात्माप्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांसुद्भवो भानुः ससबिन्दुस्सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावत्तो नैकवायो महास्यनः व्यक्तरूपस्य सहस्रचितनन्तजित् इष्टो विशिष्टस्यष्टेष्टसि खण्डीनहुषोषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदोवासवानुजः अपां निधिरधिष्ठान अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारस्सोरः सौरिजनेश्वरः अनुकूलः सतावर्ती पद्मीपद्मनिवेक्षणः पद्मनाभो रबीन्दाक्षः पद्मगर्भशरीरभृ महर्ति बुद्धो वृत्तात्मा महाक्षो गरुडध्वजः अतुलः सर भो भीमः समयज्ञोहबिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः महीधरु भवक्षु बणो देवः श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परर्दिक्परमस्पष्टतुष्टपुष्टः रामो विरामो विरजो मार्घोनेयोनयोनयः वीरःशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणप्राणदः प्रणवःपृदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनकालपरमेष्टिपरिग्रहः दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुभ्यर्प्राणुं प्रेजमव्ययम् अर्दो नर्दो महाकोशो महाभोगो महाधन अनिर्विण स विष्टो भूर्धर्मयूपो महामक नक्षत्र नेमि नक्षत्र क्षम क्षाम समीहन यज्ञयज्यो महेज्य क्रतुसत्र सतांगति सर्वदर्शी विमुक्तात्मा सर्वज्ञोज्ञानमुत्तमम् सुवृतः सुमुखः सूक्ष्मः सुखोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्वीरधारणः स्वापनः स्ववसो व्यापीनैकात्मा नैककर्मकृ वत्सरो वत्स लोवत्सी रत्नगर्भोदनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रां सुर्विदाता कृतलक्षणः गभस्तिनेमि सत्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवे सो पुत्तरोगोपतिर्गोक्ता ज्ञानगम्यपुरातनः शरीरभूतभृग्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतः सोमपुरुजिपुरिसुत्तमः विनयोजयः सत्यसन्तो सा पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महो दधिसयोन्तकः अजो महार्हस्वाभाव्यो जित्ता मित्रप्रमोदनः आनन्दो नन्दनो नन्दस्सत्यधर्मत्रिविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रितसाध्यक्षमहाश्रृङ्गः कृतान्तकृ महावराहो गोविन्दः गो सुषेणः कनकाङ्गदी गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोजतः कृष्णो दृढस्सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान्भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतसत्तमः सुधन्वाखण्डपरसु दारुडो द्रविडप्रदः दिवस्पृक्सर्वदृग्यासो वाचस्पतिरयो निजः त्रिसामासामगस्सामः निर्वाजम्बेषजम्बिष संन्यासकृच्छ मशन्तो निष्ठा शान्तिः प्रायणः सुभाङ्गः शान्ति द्रष्टा गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्तः क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीधर श्रीस श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विजितात्माभिधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वसश्चक्षु अनीत अनीशः शाश्वतः शरः भूषयो भूषणो भूतिर्विशोकस्सोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुदात्माविशोदनः अनिरुद्धो प्रतिरदः प्रज्जुं नोमितविक्रमः कालनेमिनिहावीरः सौरिस्सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेसः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपु विष्णुर्वीरोनन्तोदनुञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मग्नो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिरोस्तोत्राणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्दकरो वसुरयिता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमुनाहविः सद्गतिस्सत्कृतिस्सत्ता सद्भूतिस्सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासस्सुयमुनः भूतवासो वासुदेवः सर्वासुनलयो नलः दर्पदा दर्पदः दृप्तो दृग्धरोथापराजितः విశ్వమూర్తిర్ మహామూర్తి విశ్వమూర్తిర్మహామూర్తిప్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్తమూర్తి తాన ఏకో నైకక్క వక్తమనుకబంధుర్లోకనాదో మాధవో భక్తవత్సల సువర్ణవర్ణో హేమాంగో వరాంగందనాదీ వీరహా విషమ శూన్యో లోకస్వామి అమానీమానదోమాోకస్వామిత్రిలో सुमेधामेधजोदन्यः सत्यमेधाधराधरः तेजोवृषोद्यधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकः शृङ्गो गदाग्रजः चतुर्मौतिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुर्मात्मा चतुर्भावश्चतुर्वेदविवेकपा समावर्तो निवृत्तात्मा दुर्जयोधरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्माकृतकर्माकृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाचसनश्रृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्दः पर्जन्यपावनोनिलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः निग्रदो सुलभ सुवृतस्सिद्धशत्रुजित्शत्रुतापनः निग्रदोदुभरो त्वतश्चनुर्नान्द्रनिषूदनः सप्तैदा सहस्राश्चिस्सप्तजिह्सप्तैदासप्तवाहनः अमुर्तिरणघोचिञ्चो भयकृभयनाशनः अनुर्बृहत् कुरुसस्थूलो गुणभृद्गुर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वं सोमं सवर्धनः वारभृत्कृदिकदितो योगी योगी सः सर्वकामदः आश्रमः श्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो धमयितातमः अपराजितः सर्वसहो नियन्तानियमो यमः सत्त्ववांसात्विकस्सच्चः सच्चधर्मपरायणः अभिप्रायप्रिया होहप्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिस्वरचि हुतबुक्विभुः सूर्या सविता रविलोचनः अनन्तो हुतबुक् सुखदो नैकदोऽग्रजः अनिर्विणः सदा मर्षी लोकाधिष्ठानमत्कुतः सनात्सनातनस्तमःकपिलः कपिरव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति बुक्स्वस्ति दक्षिणः अरौद्रक्कुण्डली चक्रीविक्रमूर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेसलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः रणो दुष्कृत्यः पुण्यो वीरः वीरहारक्षणसन्तो जीवनपर्यवस्थितः अनन्तो रूपोऽनन्त त्रिजितमन्युर्पयापहः चतुरस्रो गभीरात्मा विधिसोव्याधिसोदिसः अनादिभूर्भवो लक्ष्मी सुवीरोरुचिराङ्गदः जननो जनजन्मादिभीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासप्रजागरः उद्वग सत्पदाचार प्राण दप्राण प्रा प्रमाण अम्प्राण निलयम प्राण भृत प्राण जीवन हां तत्व विदेका जन्म ब्रजचिरा तिगा हां बूर्ब वश्वस्तुर सविता प्रपिता महाहां एकनो एकन प्रतिरिग्यज्वा एकनांगो एकनवा हनहां एकना प्रत एकना कृत एकनी एकना प्रत एकनवा साधना आत्मयोनिस्वयं झातो मैखानः सामघायनः देवकीनन्दनः स्रष्टाक्षितीसप्पापनाशनः शङ्कबृन्नन्दकी सच्चक्री सार्गदन्वागदादरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नम इति वनमाली गदीसार्जी सङ्कीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीसाद्री सङ्कीचक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणु या या नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयि चुत्सोमुत्रे च मानवः वेदान्तगो ब्रह्मण्यस्य हम मणस्या क्षत्रियो विजयी भवे वेश्यो धन समृद्ध सूद्र सुखमाया धर्म प्राप्या धर्म अर्दार्दी चादमाया काम वाप्या कामी प्रजा प्रजा भक्ति मन सदोत्साह शुचि मानव मानस सहस्रम वासुदेव से यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्युनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्य रोगो दिदिमान् बलरूपगुणान्वितः मुच्यते रोगाद्बद्धो मुच्चेतबन्धनात् भयान्मुच्चेत् पीतस्तु मुच्येतापन्न आपदः दुर्घन्यातितरच्यस् रत्यासु पुरुषपुरुषोत्तमम् तुवन्नामसहस्रेण नित्यं भक्तिसमान्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणं सर्वपापविशुद्धात्मा यातिब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्यादिभयं नैवोपजायते इमं तव मदीयान श्रद्धा भक्तिसमान्वितः युज्येतात्मा सुखक्षान्तिस्त्रीधृतिकृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न नलो भोनाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौ सचन्द्रन्दार्कनक्षत्रं कं दिशो भूर्भोदधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं जगत्वसे जगद्वसेद्वर्तते तः कृष्णस्य सच सर्चा... सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकन्या कुक्षेत्रं क्षेत्रज्ञ एव च सर्वगमनामाचारः प्रथमं परिकल्पतः आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्यतः ऋषयः पितरो देवामहाभूतानि दातवः जङ्गमाजङ्गमञ्चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदासाङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं एतत् सर्व जनार्दना एको विष्णुर्महर्भूत पृथुक् के सह त्रीन लोकान् व्याप्य भूतात्मा भुजे भुजे विश्वभुग्भ्यह इम स्तव भगवत विष्णुर्सेन कीर्ति पटे पटे जयिचे पुष्त्रेय प्राप्त सुखा च विश्वरमज देव जगत प्रभुम व्यय भजंती ये पुष्कक्ष ना लते यान्ति पराभवं ॐ नम इति अर्जुनं वाच पद्मपत्रविशालाक्षपद्मनाभसुरोत्तमः भक्तानां मनुरक्तानां त्राता भवजनार्दनः श्रीभगवान् वाच व्योमान्नामसहस्रेण स्तोतुमिच्छति पाण्डव पाण्डवः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव संशयों नम इति व्यासं वाच वासनाद्वासुदेवस्य वासितं ते जगत्प्रयं सर्वभूतनिवासोऽसि वासुदेवनमोऽस्तु ते श्रीवासुदेवनमोऽस्तुत ॐ नम इति पार्वत्यों वाच केनोपायेन लघुनान् सहस्रकम् पठ्यते पण्डितैर्नित्यं स्तोतुमिच्छाम्यहं प्रभो ईश्वरं वाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीरामनाम वराननवं नम इति ब्रह्मं वाचा नमोऽस्तनन्ताय सहस्रमूर्त्ये सहस्रपादाक्षिरोरुबाहवे सहस्रनाम्ने पुरुषाय शास्वते सहस्रकोटियुगदारिणै नमः सञ्जयं वाचा यत्र कृष्णो यत्र पार्थोधनुर्धरः तत्र श्रीविजयो भूति ध्रुवानीति मतिं मर्म श्रीभगवान् वाचा अनन्याश्चिन्तयन्तो माये ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहं परित्राणायां साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विशिन्ना शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना सङ्कीर्त्यनारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते कायेन वाचा च मनसेन्द्रियित्वा बुद्ध्यात्मना वा, वा प्रकृतिस्वभावात् करोमि यद्य सकलं परस्मै नारायणायति समर्पयामि